द्वितीये मासी अथवा तृतीये चतुर्थे षष्ठे अष्टमे दशमे अथवा द्वादश मासानन्तरं वर्षानन्तरमपि एकस्मिन् शुभे दिने शिशोः उपनिष्क्रमणं करणीयम् इति वर्तते। पुराणे एवमुक्तम्। द्वादशे अहनि कर्तव्यं शिशोर्निष्क्रमणं गृहात् द्वितीये मासि वा इति। एतदनुसृत्य पुराणे उक्तं द्वादशे अहनि उपनिष्क्रमणं करणीयम् इति वर्तते। इदानीं येन केनापि तथा न क्रियते, यतः उपनिष्क्रमणं कर्तुं शिशुं गृहीत्वा बहिर्गन्तव्यं भवति, तन्न शक्यते यद्यपि। अतः इदानीम् उच्यते द्वितीये मासि भवेत् अथवा तृतीये मासि, चतुर्थे, अष्टममासे, षष्ठमासे, दशमे, द्वादशे वा मासि शिशोः बहिर्निष्क्रमणम् अर्थात् उपनिष्क्रमणं करणीयम् इति वर्तते। एतत् देवालयं प्रति गमनमेव कश्चन संस्कारः इति उच्यते। अत्र एतदेव उपनिष्क्रमणम्। मासे चतुर्थे कर्तव्यं शिशोर्निष्क्रमणं गृहात् इति पुलस्त्यः वदति। चतुर्थे मासे शिशोः गृहात् निष्क्रमणं करणीयम् इति सः उक्तवान्, पुलस्त्यः उक्तवान्। अनन्तरं भविष्यत्पुराणे एवमुक्तमस्ति। षष्ठेव्याप्यष्टमे मासि दशमे द्वादशेऽपि वा उपनिष्क्रमणं कुर्यात् तिथिवृक्षादौ प्रयाणवत् इति वर्तते। तिथिं दृष्ट्वा नक्षत्रं दृष्ट्वा शिशोः उपनिष्क्रमणं करणीयम्। यथा प्रयाणकाले अस्माभिः तिथिनक्षत्रादीनां ताराबलादीनां दर्शनं क्रियते, परिगणनं क्रियते, तथैव तिथिं दृष्ट्वा नक्षत्रादिकं ताराबलं दृष्ट्वा शिशोः उपनिष्क्रमणं करणीयम्। कदा इति चेत् षष्ठे मासे अथवा अष्टमे मासे, दशमे, द्वादशे वा मासे कर्तुं शक्यते इति भविष्यत्पुराणे उक्तम्। अत्र कर्तव्यताञ्चाह यमो धर्मविदाम्बरः ततस्तृतीये कर्तव्यं मासि सूर्यस्य दर्शनम्, चतुर्थे मासि कर्तव्यं चन्द्रस्यैव तु जन्मनः, उभयोर्दर्शनं चापि चतुर्थे मासि वा भवेत्। चतुर्थे मासि कर्तव्यं बालस्य आदित्यदर्शनम्, चतुर्थे मासि कर्तव्यं शिशोश्चन्द्रस्य दर्शनम् इति वर्तते। अर्थात् धर्मज्ञेषु अयं श्रेष्ठः यमः, यमः इति अयं यमः न यमधर्मराजः न, किन्तु यमः इति कश्चन स्मृतिकारः, स तु एवं वदति। शिशोः तृतीये मासि उपनिष्क्रमणं करणीयम्। अर्थात् किं? देवालयं प्रति गमनम्। देवालयं प्रति यदा गमनं भवति तदानीं शिशोः सूर्यस्य दर्शनं भवति इत्येव अर्थः। एवञ्च सूर्यस्य दर्शनं करणीयम् इति वर्तते। अयमेव संस्कारः इति केचन वदन्ति। अपि च चन्द्रस्य दर्शनमपि भवेत् इति वर्तते। अतः बहिर्निष्क्रमणं यदि क्रियते तर्हि चन्द्रस्यापि दर्शनं भवति इति। एवञ्च उभयोः चन्द्रसूर्योरुभयोः दर्शनं शिशोः करणीयम् इति वर्तते। अतः द्वादशे अहनि न भवति, तृतीये मासे चतुर्थे मासि वा एवम् उपनिष्क्रमणं कर्तुं शक्यते। अत्र वैकल्पिकः पक्षः। सूर्यदर्शनं चतुर्थे मासि करणीयम् इति वर्तते, चन्द्रदर्शनमपि चतुर्थे मासि करणीयम् इति वर्तते। एवञ्च उभयोः दर्शनम् एकस्मिन्नेव मासे कर्तुमपि शक्यते, तथैव कृतं चेत् वरम्। एवं षष्ठाष्टमादावपि निष्क्रान्तशिशूनां सूर्यदर्शनं वा चन्द्रदर्शनं वा इष्टदेवतानमस्कारो वा कारयितव्यः इति उच्यते। एवं षष्ठ अष्टमादावपि षष्ठे मासे अथवा अष्टमे मासे
शिशोः निष्क्रमणं कर्तुमपि शक्यते। सूर्यदर्शनं तदानीम् आवश्यकं भवति। चन्द्रदर्शनमपि कर्तुं शक्यते। एतस्मिन् विषये न बहुच्यते। गृह्यसूत्रेषु भवतां यथा कथितं वर्तते तदनुसृत्य व्यवस्था करणीया इति उच्यते। अतः दशमे मासे अथवा द्वादशे मासे शिशोः शिशुं स्वीकृत्य पुनः किं कुर्वन्ति? तत्र खट्वारोहः क्रियते। खट्वायां शिशुं स्थापयन्ति। तत्र खट्वायां शिशुं स्थापयित्वा अनन्तरं तत्र दोलारोपणं करणीयम् इति वर्तते। प्रदोषकाले रात्रि अनन्तरं वा शिशोः खट्वारोपणं करणीयं, दोलारोपणं करणीयम् इति वर्तते। अपराह्नकाले मध्यरात्रौ पुनः शिशुं स्वीकृत्य दोलारोपणं न करणीयम्। प्रातःकाले पूर्वरात्रौ शिशुं पुनः शिशोः दोलारोपणं न करणीयम्। अपि च माता वर्तते, अतः द्वादशे अहनि शिशुं पुनः दोलारोपणं कर्तुमपि शक्यते। एवञ्चेत् द्वितीये मासि शिशोः उपनिष्क्रमणं कर्तुमपि शक्यते इत्यादिकं तत्र उक्तं वर्तते। एवम् इति निष्क्रमणनिरूपणम्। उपनिष्क्रमणाख्यसंस्कारः समाप्तः। अनन्तरं कर्णवेधः इति वर्तते। ज्योतिषशास्त्रे एवमुक्तं, कार्तिके पौषमासे वा चैत्रे वा फाल्गुनेऽपि वा कर्णवेधं प्रशंसन्ति द्वादशे मासि जन्मतः पुनः यदा कार्तिकमासः आगच्छति, पौषमासः अथवा चैत्रमासः फाल्गुनमासो वा, तदानीं कर्णवेदं प्रशंसन्ति। द्वादशे मासि जन्मतः अथवा द्वादशे मासि च कर्णवेदं कर्तुं शक्यते। षोडशे अहनि मासे वा षष्ठे वा सप्तमेऽपि वा अष्टमे वत्सरादर्वाङ् न खण्डतीति ऋक्षयोः एतदुच्यते। पुनः षोडशे अहनि जन्मतः षोडशे अहनि षोडशे दिवसे अथवा एकमासानन्तरं षष्ठे मासे सप्तमे मासे अष्टमे मासे वत्सरात् अर्वाङ् अर्थात् एकवत्सरात् पूर्वमेव कर्णवेदं करणीयम् इति वर्तते। तत्र खण्डतिथिः इति भवति। एवञ्च खण्डतिथिमध्ये वेदनं न करणीयम्। अपि च खण्डतिथिः नाम एकस्मिन् दिने अर्धदिनं यावत् तिथिर्भवति, तदानीं न करणीयम्। अपि च यदि एकस्मिन्नेव दिने तिथित्रयाणां समायोगः यदि भवति तर्हि तद्दिनेऽपि कर्णवेधनं न करणीयम् इत्युच्यते। एवं खण्डनक्षत्रं नाम किम् इति चेत्, नक्षत्रद्वयं यस्मिन् दिने भवति तत् खण्डनक्षत्रम् इत्युच्यते। तस्मिन् दिने अशुभं भवति, कर्णवेदं न कुर्यात् इत्युच्यते। पूर्णनक्षत्रं यस्मिन् दिने भवति तद्दिने शिशोः कर्णवेदनं करणीयम्। एवञ्च तिथेः नक्षत्राणाञ्च पूर्णरूपेण यदा भवति तदानीं कर्णवेदनकार्यक्रमः अत्यन्तं प्रशस्तः इत्युच्यते। रात्रिकाले, सन्ध्याकाले, मध्याह्ने कर्णवेदनं न करणीयम्।
मध्याह्नसमये तु सर्वथा कर्णवेदनं न करणीयमेव। कर्णवेदनार्थं लग्नात् अष्टमस्थानं यद्वर्तते तत् शुद्धमस्ति वा न वा इति ज्योतिष्कैः सम्यक् विचार्य अनन्तरं तत्र लग्नात् अष्टमस्थाने यः कोऽपि ग्रहः न भवेत् तद्दिने कर्णवेदनं करणीयम्। तदेव उच्यते कर्णवेदनलग्नस्य नेष्टाः सर्वेष्टमस्थिताः इति। मुहूर्तदर्पणे एतद्वाक्यं वर्तते। तत्र कर्णवेदनं पुनः लग्नात् अष्टमस्थाने यः कोऽपि ग्रहः न भवेत्, शुभचन्द्र शुभनक्षत्रम् इत्यादि गुणगणयुक्ते दिवसे गुरुवासरे शुक्रवासरे कर्णवेदनं कर्तुं शक्यते। सोमवासरे बुधवासरे च कुर्यात्, तत्र चिन्ता नास्ति इति मुहूर्तदर्पणे उक्तम्। गुरुशुक्रयोः केन्द्रस्थाने अवस्थानं भवेत्। दशमलग्ने सप्तमचतुर्थ राशीणां केन्द्रं यद्वर्तते सिंहादि शीर्षोदय राशौ पुनः कर्णवेदनं कर्तुमपि शक्यते। कुम्भराशौ वृश्चिकराशौ सिंहराशौ एतत् सर्वं विहाय मंगलवासरं भानुवासरं शनिवासरम् इति एतादृशवासरान्नपि विहाय अवशिष्टेषु दिवसेषु कर्णवेदनं कर्तुं शक्यते। दिनच्छिद्रं भवति, व्यतिपातः, विष्टियोगः, वैद्युतियोगः इति वर्तते। एतत् सर्वं विहाय शुभे योगे कर्णवेदनं करणीयम्। अपि च शिशोः दन्तजननात् पूर्वं मातुरुत्संगे यदि भवति, अर्थात् शिशोः गमनादि कार्यात् पूर्वमेव कर्णवेदनं करणीयम्। कश्चन कर्णवेदः केन कर्तव्यम् इति वर्तते। शौचिकः वेदयेत् कर्णं दक्षिणं वामकं ततः इति वर्तते। शौचिकः इति वर्तते, सूचिः इति वर्तते। सूचिं गृहीत्वा सः कर्णवेदनं कर्तुं समर्थो वर्तते शौचिकः। अतः शौचिकः कर्णं वेदयेत्। प्रथमतः दक्षिणम्, अनन्तरं वामकर्णं वेदयेत्। सौवर्णताम्ररूप्याय सूच्या द्विगुणसूत्रया तदुच्यते। सौवर्णसूचिः भवेत् अथवा ताम्रसूचिः भवेत्, रूप्यसूचिः वा भवेत्। एवञ्च तया सूच्या कर्णवेदनं करणीयम्। द्विगुणसूत्रया इति वर्तते। अस्य अर्थः कः इति चेत् कर्णवेदनम् इति यदुच्यते तत्पुनः तत्र सुवर्णसूचिः भवेत्, ताम्रसूचिः, रजतसूचिः, अनन्तरं आयससूचिः इत्यादि सूचयः बह्व्यः वर्तन्ते। तत्र एतैरेव कर्णवेदनं करणीयम्। तदपि रेवती नक्षत्रे, मृगशिरा नक्षत्रे, हस्ता नक्षत्रे, चित्र, आर्द्र, श्रवण, उत्तरा नक्षत्रे, तथैव पुष्य पुनर्वसु नक्षत्राणि च कर्णवेधस्य योग्यानि भवन्ति। वायुदेवताकः स्वाति नक्षत्रम्, अश्विनी नक्षत्रम्, मित्रदेवताकम् अनुराधा नक्षत्रम्। एतेषु नक्षत्रेषु कर्णवेदनं न करणीयम् इति केचन वदन्ति। गुरुवासरे शुक्रवासरे कर्णवेदनम् अत्यन्तं प्रशस्तम् इति च केषाञ्चित् अभिप्रायः।
येषाञ्चिन्मतम् द्वितीया तृतीया पञ्चमी सप्तमी दशमी त्रयोदशी तिथिषु कर्णवेदनं करणीयम् इति मुहूर्तदीपिकायाम् उक्तम्। अतः एवञ्च शुभनक्षत्रं शुभतिथिं च ज्ञात्वा तद्दिने कर्णवेदनं करणीयम्। अस्माभिः न करणीयम्। सौचिकः इति भवति, सूचिं गृहीत्वा सः सूचिं गृहीत्वा वेदनं करोति। तत्र स तु कुशलः चतुरः निष्णातो भवति। अतः सौचिकः एव कर्णं प्रथमतः दक्षिणकर्णं वेदयेत्, अनन्तरं वामकर्णं वेदयेत्। सौवर्णं ताम्रं रूप्यम् आयस सूचयः भवन्ति, तद्गृहीत्वा तथा करणीयम् इति वर्तते। नक्षत्राणां गणनमपि कृतं। तत्र शुभे नक्षत्रे एतत् सर्वं करणीयम् इति वर्तते। एवञ्च कर्णवेदनाख्यसंस्कारः समाप्तः। इदानीम् अन्नप्राशनसंस्कारः इत्युच्यते। अन्नप्राशनस्य कालः कः? कस्मिन् काले इदं प्रथमतया शिशोः अन्नस्य प्राशनं करणीयम् इति वर्तते। अन्नप्राशनम् इति कश्चन संस्कारः। तादृशसंस्कारानन्तरम् अन्नप्राशनं शिशोः करणीयम्, पित्रा करणीयम् भवति। अतः अयं संस्कारः महत्त्वं स्वीकरोति इति अस्माभिः ज्ञातव्यम्। अथ काला निरूप्यन्ते अन्नप्राशनकर्मणः। कालाः निरूप्यन्ते। इदानीम् अन्नप्राशनाख्य कर्मणः कृते कस्मिन् काले अन्नप्राशनं करणीयम् इत्यस्मिन् विषये कालाः निरूप्यन्ते। षष्ठे वाप्यष्टमे मासि पूर्णे संवत्सरेऽपि वा यथा शास्त्रं कर्तव्यम् अन्नप्राशनकर्मणि। अन्नप्राशनाख्यं कर्म यथा शास्त्रम् अस्माभिः करणीयम्। यतः षष्ठे मासि करणीयं कर्तुं शक्यते शिशोः, अष्टमे मासि अथवा संवत्सरपूर्णानन्तरं शिशोः अन्नप्राशनाख्यं कर्म अस्माभिः कर्तव्यं भवति। तदानीं पुरोहितस्यापि आवश्यकता वर्तते। तमानीय तदुक्तप्रकारेण अन्नप्राशनाख्यं कर्म करणीयं भवति। अत्र यमः आह ततो अन्नप्राशनं कार्यं षष्ठे मासि यथाविधि अष्टमे वाथ कर्तव्यं यदिष्टं मङ्गलं कुले। यदिष्टं मङ्गलं कुले इति वर्तते। षष्ठे मासि शास्त्रोक्तविधिमनुसृत्य करणीयम् अन्नप्राशनम्, अथवा अष्टमे मासि अन्नप्राशनं कर्तुं शक्यते। अपि च अन्नप्राशनं वंशस्य, अस्माकं कुलस्य, अस्माकं गृहस्य च मङ्गलसूचकं भवति। अतः शुभनक्षत्रं दृष्ट्वा ज्योतिष्कैः विचार्य तस्मिन्नेव दिने अन्नप्राशनाख्यं कर्म करणीयम् इति उच्यते। अतः अन्नप्राशनाख्यं कर्म बृहत् कर्म इति अत्यन्तं वैभवेन तत्कर्म पूर्वं कारयन्ति स्म। अत एव शङ्कः वदति संवत्सरात् प्राक् संवत्सर इत्येके। शङ्कः वदति केचन वदन्ति शिशोः एकवर्षात् पूर्वम् अन्नप्राशनं करणीयम् इति वर्तते। अन्ये किं वदन्ति इति चेत् एकवर्षस्य पूर्णानन्तरम् अन्नप्राशनं करणीयम् इति वर्तते। तदपि शङ्कस्य अभिप्रायः। एवं गर्गाचार्यः अत्र किं विशेषं वदति इति पुनः आगामिन्यां कक्षायां वयं पश्यामः। हरये नमः। अद्य एकादशी किल? आमाचार्य।